शिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् शिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् नित्यानन्द परमशिवोऽहम् ॐ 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 नित्यानन्द परमशिवोऽहम् शिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् शिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् शिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् शिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् शिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द।
is me. That even I worship, I am him. Yes. Nityanandam paramasukadam kevalam jnanamutim dvanvatitam gagana sadusham tatvamasyadilaksham ekam nityam vimalamachalam sarvadi sakshibhutam bhavatitam trigunarahitam sadgurum tam namami. Nityanandeshwar Paramashiva Samarambam Nityanandeshwari Parashakti Madhyamam Aspadacharya Pariyantam Vande Guru Paramparam. Dala De Drupunri Nitilakrita Kasturi Tilakaha Puranmala Dhara Smrita Kadi Kaupi Navasanaha Nadano Dushtarum Shirashipani Rajam Shashikalam Pradipa Sarvesham Arunagiri Yogi Vijayate Oma Chamya. Om Bhadram Karne Bishrane Abadevaha Bhadram Pashe Maksha Bhirjatraha Serangai Ishushtabhagam Sastinobihi Hishema Devaritayadayuhu Swasti Nendro Vriddashavaha Swasti Nafkosha Vishavedaha Swasti Nastaksho Arishtanemihi Swasti Nobrihaspare Dadatu Om Shanti Shanti Shantihi Om Asya Shri Rudra Adhyaya Prashtabha Mantrasya अगोर ऋषि अनुष्टुप चंदः शंकर शनमोते स्वरूपो योसावा विद्या परम पुरुषस्य हेषु रुद्रो देवता नमः शिवायेति बीजं शिवतरायेति शक्तिः महादेवायेति कीलकं श्री सांब सदाशिव प्रसाद सिद्ध्यर्थे जपे विनियोगः ओम अग्निहोत्रात्मने अंगुष्ठाभ्यां नमः दर्शिभो नमः सात्मने तर्जनीभ्यां नमः चातुर्मास्यात्मने मध्यमाभ्यां नमः विरोधपशुबन्धात्मने अनामिकाभ्यां नमः ज्योतिष्वमात्मने कनिष्ठिकाभ्यां नमः सर्वकृत्वात्मने करतलतलपृष्ठाभ्यां नमः अग्निहोत्रात्मने हृदयाय नमः दर्शिपो नमः सात्मने शिरसे स्वाहा चातुर्मास्यात्मने शिखाये वशते विरोधपशुबन्धात्मने कवचायुहं ज्योतिष्वमात्मने नेत्रत्रयाय वौषते सर्वकृत्वात्मने अस्त्राय फटे भोभुवस्वरो मिटितिक् बन्धः ध्यानम् आपातालभस्तलान्तभुवन ब्रह्माण्डमा विस्फुरते ज्योतिष्पादिकलिङ्गमौलिविलसद्भुवनेन्दुवान्तामृतैः अष्टोकाव्रतमेकमैशमनिशं रुद्रानुवाङ्कांचपन्ने ध्याये दीक्षितसिद्धये दिवपदं विप्रो विचिन्त्ये शिवं ब्रह्माण्डव्याप्तदेहापसितहिमरुजाभासमाता भुजङ्गैः कंटे काला कवर्ता कलित शिकला छंद गोदंत हस्ताः यक्षा रुद्राक्ष माला प्रकृति विभवा शांभवा मूर्ति वेदाः रुद्राशी रुद्र सूक्त प्रकृति प्रकटित विभवा न प्रयच्छन्त सौख्यम् ओम गणानांत्वा गणपति गुं हवामहे कविं कवीनां भुवमष्टवष्टमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान् शृण्वन्नोतिपिस्थित साधनम् ओम श्री महागणपतये नमः संचमे मयस्य मे प्रियंच मे कामस्य मे कामस्य मे सौमयसश्च मे भद्रंच मे श्रेयस्य मे पश्यस्य मे यशस्य मे भगस्य मे द्रविणंच मे यंताच मे दत्ताच मे क्षेमस्य मे दिशिस्व मे विश्वंच मे वहस्य मे संविच मे ज्ञातंच मे सूश्च मे प्रसूश्च मे क्षीरंच मे लयस्य मृतंच मे अमृतंच मे यक्ष्मंच मे नामयस्य मे जीवात्ष्ट मे दीर्घायुक्तंच मे न मित्रंच मे भयंच मे सुगंच मे शयनंच मे सुशाच मे सुदिनंच मे ओम शांति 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 ही। ओम ओम नमो
भगवते रुद्राय ओम नमस्ते रुद्रमन्य भवतो तैषवे नमः नमस्ते सुदन्वने बाहुव्यामृते नमः याय तैष शिवतमा शिवं बभूव ते धनुः शिवा सरव्याय दवतया नो रुद्रमृदय याते रुद्र शिवा तनुर्घोरा पापकाशिनी दयानस्तनुवाशन्तमया गिरिशन्ताभिचाकशीः यामिषं गिरिशन्तहस्तेऽधिवश्यस्तवे शिवाङ्गिरिततां कुर्माहि गुं ते पुरुषं जगते शिरे लभते सा त्वा गिरिशाच्चा वदामसि यथा न सर्वमिज्जगत यक्ष्वगं सुमना असते अद्य वोचदिति वक्ता प्रतपो दैव्योऽभिषके अहीरस्य सर्वा आञ्जन्वयन् सर्वा आश्चयातु धान्यः असौ यस्ताम्रो अरुदौत बभ्रश्चिमङ्गलः येच्छेमागुं रुद्राभितो दिक्षुश्रुता सहस्रशो वृत्ताहुमहे असौ यवषत्परिणेन क्रीवो विलोहितः ततैनं गोपादिसन्दर्शन्नुदहार्यः ततैनं विश्वाभूतानिषदिष्टमृदयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीदृशे अतो ये अस्य सत्त्वनो हन्ते द्योकरन्नवः प्रमुं सदन्दनस्तुभयोरातियोच्याम् याच्युते हस्तैश वःपराता भगवोपपा अवतत्य तदुष्पकं सहस्राक्षिदिते शिवे क्षीरसल्यादामुका शिवो नस्तु मना भवा विद्यङ्गनस्पभिरोभिजल्लोभानवागुंहता अले सन्नद्ये शिव आविर्षति सङ्गतिः याते हेतुर्मे दुष्टभस्ते बभूव ते ददुः तयास्मान् विस्तुतस्तव यक्ष्वया परिबुद नमस्ते यस्वायदायालादृष्टदे उभाभ्याम् उदते नमो बाहुभ्यां तव दन्वने परिते दन्वदो हेतिरस्मादिनस्तु विश्वतः अतो यशतिस्तवारे अस्मन्निदेहितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय श्रीकालाद्विपालाय कालाग्निरुद्राय नीलकण्ठाय नित्यानन्दाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेताय दिशाजपतये नमो नमो विश्वेभ्यो हरिकेशेभ्य पशूनां पतये नमो नमस्तस्मिञ्जराय कृषिवते पतीनां पतये नमो नमो बब्धुषाय विद्यादिनेनानां पतये नमो नमो हरिकेशाय परिचिरे कृष्णानां पतये नमो नमो भवत्य हेतेः कथा पतये नमो नमो रुद्राय तथा विवेक्षेत्राणां पतये नमो नमः सूतायाहं च यवनानां पतये नमो नमो रोहिताय सपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्तुतायौषधीनां पतये नमो नमो उच्चैर्कोशाय क्रन्दसे पत्तीनां पतये नमो नमः पृष्ठभीताय धावते सत्तनां पतये नमः नमस्तः मानाय दिव्यादिना व्यादिनीनां पतये नमो नमः ककुबारि सङ्गिने एष्टेत्यानां पतये नमो नमः निसङ्गिरे सिधिमते तस्करानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो नितेरवे परिचराय अरिण्यानां पतये नमो नमस्तिकादिभ्यो जिकाशुं सव्योमुष्टताम् पतये नमो नमस्तिमभ्यो न सञ्चरभ्यप्रपन्तानां पतये नमो नम उष्टिभिरे गिरिचराय कुलुञ्चानां पतये नमो नम इषिमभ्यो दन्वाविभ्यश्च वो नमो नम आतन्वादेभ्यप्रतिदलादेभ्यश्च वो नमो नम आयच्छभ्यो वृषिभ्यश्च वो नमो सभ्यो विद्यभ्यश्च वो नमो नम आसीनेभ्यश्च यानेभ्यश्च वो नमो नम सभ्यो जागृद्भ्यश्च वो नमो नमस्तिष्ठभ्यो दावद्भ्यश्च वो नमो नमस्तभाभ्यभ्यश्च वो नमो नम अस्तेभ्यो स्वपतिभ्यो
यस्यवो नमः नमः आव्यादिनीभ्यो विविध्यन्ति व्यस्यवो नमो नम उगनाभ्यस्ति संहति व्यस्यवो नमो नमो वृत्तेभ्यो वृत्तपदेभ्यस्यवो नमो नमो व्रातेभ्यो व्रातपतिभ्यस्यवो नमो नमो घनेभ्यो घनपतिभ्यस्यवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यस्यवो नमो नमो महाभ्यः क्षुल्लकेभ्यस्यवो नमो नमो रतिभ्यो रतेभ्यस्यवो नमो नमो रतेभ्यो रतपतिभ्यस्यवो नमो नमः सेनाभ्यस्तेनानिभ्यस्यवो नमो नमः शत्रुभ्यस्तङ्गहीतृभ्यस्यवो नमो नमः तप्तभ्योरथखालेभ्यस्यवो नमो नमः कुलालेभ्यः कर्मरेभ्यस्यवो नमो नमः कुञ्जिष्टेभ्यो निषादेभ्यस्यवो नमो नमः इषद्भ्यो दन्वकृभ्यस्यवो नमो नमः मृगयुभ्यस्वनिभ्यस्यवो नमो नमः सभ्यस्तगतिभ्यस्यवो नमः नमो भवाय च रुद्राय च नमः गर्वाय च पशुपतये च नमो नीलग्रीवाय च शिचिकन्ताय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शरदन्दने च नमो गिरिशाय च शितिविष्टाय च नमो मीदुष्टमाय च शिमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्ध्वने च नमो अग्र्याय च प्रथमाय च नमः आशवे च गिराय च नमः श्रीप्राय च श्रीध्याय च नमः ॐन्याय च वस्वन्याय च नमः स्तोतस्याय च द्वितीयाय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च स्वगर्भाय च नमो जगन्याय च भुत्नियाय च नमः शोभ्याय च प्रतिसर्याय च नमो याण्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमो लोक्याय च वसान्याय च नमो वन्याय च कक्षाय च नमः तवाय च प्रतिष्ठवाय च नमः आशिषेनाय चाशुरताय च नमः शूराय च वविन्दते च नमो वर्मिणे च वरूषिणे च नमो बिल्विने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुव्याय च हनन्याय च नमो दृष्टवे च प्रमिषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च शिवते च नमः वीक्ष्णेशवे च युदिने च नमः वायुदाय च सुदन्दने च नमो शुच्याय च पत्याय च नमः कात्याय च नीत्याय च नमो सूर्यरस सरस्याय च नमो नाद्याय च वैशङ्काय च नमो कूप्याय च वश्याय च नमो वश्याय च वश्याय च नमो नित्याय च विद्युत्याय च नमो ईप्रियाय च तप्याय च नमो
वास्याय च रेष्याय च नमः वास्तव्याय च वास्तुपाय च नमो ॐ नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे बताय च दूरे बताय च नमो मन्ते च हनीयसे च नमो नित्येभ्यो हरिशेषेभ्यो नमः ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च वयस्कराय च नमः शिवाय च शिवकराय च नमः श्रीचाय च तुल्याय च नमः कायाय च भार्याय च नमो यजेदाय चोत्करणाय च नमः आचार्याय च लाज्याय च नमः षष्ट्याय च पेण्याय च नमः पितक्याय च प्रवाह्याय च नम इरिण्याय च प्रपत्याय च नमः किंशिलाय च क्षयराय च नमः कपर्दिने च पुनस्तये च नमो भूत्याय च दृष्ट्याय च नमः कल्प्याय च गेन्याय च नमः कार्त्याय च गह्वरेष्ठाय च नमो हृदयाय श्रीदेष्याय च नमः पादुं सव्याय च रजस्याय च नमो शिष्याय च हरित्याय च नमो लोक्याय चोलक्याय च नमः ओम्याय च सोम्याय च नमः कन्याय च पर्णसध्याय च नमः स्वगुरमानाय च विद्धते च नमः आक्षिरते च प्रक्षिरते च नमो भक्तिरिकेभ्यो देवानागुं हृदयेभ्यो नमो विच्छिन्नकेभ्यो नमो विच्छिन्नभक्तेभ्यो नमः आनिहत्तेभ्यो नमः आमि भक्तेभ्यः द्रापे अन्धसस्पते दरिद्रनीललोहितां येषां पुरुषाणां येषां पशूनां मा बेर्मा रोमो येषां किञ्चन मम ते या ते रुद्रशिवा तनुशिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजीतया नो मृगजीवसे इमागुं रुद्राय तव शोकपर्तिले क्षयद्वीराय प्रवरावहे गतिं यतादस्तमसद्युपते चतुष्पते विश्वं पुष्पं ग्रामे अस्मिन्ननातुरं मृदानो रुद्रो तनोमयश्चयद्वीराय नमसाविदेमते यस्यं च यस्यमनुराज चे पिता तदस्यागतौ रुद्रप्रणीतौ मानो महान्तमुत्तमानो अद्भुतं मानुक्षन्तमुत्तमानो उक्षितं मानवदीश्वरं मोतमातर्यं प्रियामानो सनवो रुद्रदीर्षः मानसोचेतने मानायुषि मानो गोषि मानो अश्वीर्षः वीरान् मानो रुद्रभामिको बलिः विश्वन्तो नमसाभिधेमते आराध्य भोग्यहुतपूरिषद्वे यत्वीराय सुं नमस्येते अस्तु रक्षा च नो अर्जदेव ब्रूहिता च शर्म यक्षद्विपराः सुहिश्रुतं गच्छ सदं युवानं मृगन्नदीनोपहक्तमुख्यं यदा चरित्रे रुद्रस्तवानो अन्यन्ते अस्मिन्वन्तुषेदाः परिणो रुद्रहेतेर्मिन्तोपत्येकस्तुमतिरकायोः अवस्थिरमघ्वभ्यस्तु नु समीर शोकायतनयाय मृदय नीदुष्टवशिवतव शिवो न समनाभव परमे वृक्षाय दण्डिताय चित्तम्बसादा शर्पिणा संवृत्यदाजिः विचिरिदविलोहितनमस्ते अस्तु भगः यास्ते सहस्रकं हेतज्ञोन्यहस्तमिव पञ्चताः सहस्राणि तासुदा वा भूत्व हेतयः तासामि
शान भगवत कराची नाम का सुधी सहसा रुद्रद्यां सहस्रयो जने बदन्मादिदन्मति ओम दंडद्वारंदरालशानित्यपुष्टांकरीशिनी ईश्वरी गुम सर्वभूतानां तायमोपपये श्रियं गंधांदारयामि। गंधस्योपर हरिद्रा कुंकुमं समर्पयामि। पुष्पं समर्पयामि। दुपहा ओ मघोरेभ्यो रघोरे जगो रघोरे तरे सर्वे Thank you.
पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति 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 ही। हरि ओम दत्त सर्वं भगवते नित्यानंद परमेश्वर पारगापमस्तु। ओम नित्यानंदम।